नमः सर्वेभ्यः। कर्नाटकसंस्कृतविश्वविद्यालयस्य काव्य इति परीक्षायाः व्याकरणामृतम् इति पुस्तकस्य अध्ययनार्थं सर्वेषां स्वागतम्। अद्य प्रथमपाठम् आरभामहे। प्रथमः पाठः अस्ति विभक्त्यार्थप्रकरणम् इति। विभक्त्यार्थप्रकरणम् इति कारकप्रकरणमेव किञ्चित् भिन्नम्। अत्र विभक्त्यार्थं बोधयति, कारकप्रकरणं नास्ति एतत्। अस्तु, अत्र प्रथमः पाठः अस्ति विभक्त्यार्थप्रकरणम्। अपदं न प्रयुञ्जीत इति व्याकरणनियमः लोकानुगुणश्च। अपदं न प्रयुञ्जीत इति व्याकरणनियमः। पदम् एव तस्य एव उपयोगं कुर्मः। अपदं न प्रयुञ्जीत इति नियमः अस्ति, व्याकरणनियमः अस्ति। प्रयुञ्जीत इत्युक्ते युज् धातु, अत्र आत्मनेपदी अस्ति, विधिलिङ्गलकारः प्रथम एकवचनं। अपदं न प्रयुञ्जीत इति व्याकरणनियमः लोकानुगुणः। इत्युक्ते यः पदः नास्ति तस्य प्रयोजनं, तस्य उपयोगं न करोतु इति। पदम् इत्युक्ते किं? पदं सुबन्तं तिङन्तं वा भवति। सुप् तिङन्तं पदम् इति पाणिनेः नियमः अस्ति, सूत्रम् अस्ति। सुबन्तं च तिङन्तं च पदं भवेत्, अन्यत् पदं नास्ति, एवम् अस्ति। एवं नियमः, एवं सूत्रम् अस्ति, पाणिनेः सूत्रमस्ति। अतः पदम् एव उपयोगं कुर्मः। अपदं न प्रयुञ्जीत इति व्याकरणनियमम् अस्ति। तत्र सुप्रत्ययाः भवन्ति कारकादिषु अर्थेषु सुबन्तानाम् उपयोगं भवति। कारकं च क्रियान्वयी। कारकाः के? कारकं ते क्रियान्वयी, तस्य अन्वयं क्रियया सह भवति। कारकस्य अन्वयं क्रियया सह भवति। यस्य अन्वयं साक्षात् क्रियापदस्य सह भवति तदेव कारकम्। अत्र उदाहरणार्थं रामेण वाली हतः। अत्र हतः अथवा रामः वालिं हन्ति। अत्र हन्ति क्रियापदमस्ति, रामस्य अपि च वाली द्वयोः अपि अन्वयं क्रियायाः सह भवति। अतः रामः कर्तृ भवति, वालिः कर्मः भवति। एवं कारकस्य अन्वयः क्रियायाः सह भवति। क्रियासम्बन्धानि क्रियासम्बद्धानि क्रियानिष्पादकानि सर्वाणि कारकाणि इत्युच्यते। क्रियया सम्बद्धानि, यस्य सम्बन्धः क्रियया सह भवति, अपि च निष्पादकानि क्रिययाः साधनार्थं निष्पादनार्थं यः शब्दः तत्र उपयुज्यन्ते ते सर्वे कारकाणि इति उच्यन्ते। क्रियया सम्बन्धानि अपि च क्रियानिष्पादकानि च सर्वाणि कार्याणि कारकाणि इति उच्यन्ते। क्रियायाः उपकारिणि साक्षात् परम्परया वा यानि न भवन्ति तानि कारकाणि न भवितुमर्हति। येषां शब्दानां, येषां पदानां साक्षात् क्रियया सह सम्बन्धः न भवति अथवा क्रियासिद्ध्यर्थम् उपकारं न भवति,
ते कारकाणि न भवितुमर्हति। तानि च कारकाणि षड् इति निर्दिशन्ति। कारकाणि षट् इति निर्दिशन्ति। के ते? अत्र दत्तमस्ति कर्त्रा कर्म च करणं सम्प्रदानं तथैव च अपादानादिकरणम् इत्याहुः कारकाणि षट्। कर्ता कर्म च करणं सम्प्रदानं तथैव च अपादानादिकरणम् इत्याहुः कारकाणि षट् इति आहुः। इत्याहुः आहुः इत्युक्ते इति उच्यन्ते। इत्याहुः इत्युक्ते इति उच्यन्ते कारकाणि षट्। षट् कारकाणि सन्ति। के ते? कर्त्र कर्म च करणं च अपादानं तथैव सम्प्रदानम् अपि च अधिकरणम्। एते षट् कारकाणि। अत्र एतद् ज्ञातव्यं कारकाणि भिन्नानि विभक्तयः भिन्नानि। विभक्तयः इत्युक्ते शब्दस्य उत्पत्तिः ते सुप्रत्ययाः भवन्ति। प्रत्ययाः एव विभक्तयः। कारकः इत्युक्ते ते अर्थं बोधयन्ति। क्रियया सह सम्बन्धं तत् अपि च क्रियासिद्ध्यर्थं तस्य उपयोगमपि भवति। विभक्ति इत्युक्ते शब्दस्य निष्पत्त्यर्थं शब्दस्य व्युत्पत्त्यर्थम् एतेषां विभक्तयः तेषाम् उपयोगः भवति। ते एव विभक्तयः। अस्तु, एतद् ज्ञातव्यम्। अथैव तत्र सप्तविभक्तयः सन्ति। प्रथमा द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमी। सप्तविभक्तयः सन्ति। सम्बोधना अपि सन्ति अपि अस्ति। अतः अष्टविभक्तयः भवन्ति। किन्तु कर्म कारकाणि षट् कारकाणि एव भवन्ति। तत्र षष्ठीविभक्ति अपि कारकः न भवति। किमर्थम् इत्युक्ते षष्ठीविभक्ति सम्बन्धम् एव सूचयति। अत्र पश्यतु, राजा गङ्गातीरे गोष्ठात् विप्राय। राजा हस्तेन विप्राय गोष्ठात् गां गङ्गातीरे ददाति। अत्र अयोध्यायाः राजा हस्तेन विप्राय गोष्ठात् गङ्गातीरे गां ददाति। अत्र पश्यतु, ददाति इति क्रियापदः अस्ति। तस्य राजा ददाति, गां ददाति, हस्तेन ददाति, विप्राय ददाति, गोष्ठात् ददाति, गङ्गातीरे ददाति। एवं सर्वे पदानि, एते सर्वे पदानि, षट् पदानि, तेषां सम्बन्धः क्रियापदस्य सह भवति। किन्तु अयोध्यायाः इति शब्दमस्ति खलु, अयोध्यायाः, तस्य सम्बन्धं क्रियायाः सह न भवति। राजा इति अस्ति खलु, तस्य पदस्य सह भवति। अयोध्यायाः राजा ददाति। अयोध्यायाः ददाति इति न भवति। गङ्गातीरे ददाति, राजा ददाति, गां ददाति, हस्तेन ददाति, विप्राय ददाति, गोष्ठात् ददाति। एते सर्वे शब्दाः ददाति इति क्रियापदस्य सह सम्बन्धं तत्र अस्ति। किन्तु अयोध्यायाः षष्ठीविभक्ति अस्ति खलु, अयोध्यायाः, तत् सम्बन्धकारकं तत् कारकं नास्ति। तस्य सम्बन्धं क्रियायाः सह न भवति। तस्य सम्बन्धं भवति राजा इति अस्ति खलु, तस्य सह भवति। अतः षष्ठीविभक्ति षष्ठी सम्बन्धकारकः अस्ति खलु, तत् कारकं न भवति इति एतत् ज्ञातव्यम्। अस्तु, अग्रे गच्छामः। कारकादिषु अविहिताः सम्बन्धार्थे विहितः षष्ठीकारकविभक्तिरिति नोच्यते। तदेव अहम् उक्तं खलु, कारकादिषु अविहितः। अत्र पश्यतु, क्रियापदेन अयोध्याः इति शब्दः न विहितः। अन्ये सर्वे शब्दाः विहिताः।
अन्ये सर्वे पदाः क्रियापदेन विहिताः सन्ति। अयोध्यायाः इति शब्दः अस्ति खलु, तस् शब्दः क्रियापदेन ददाति इति पदेन न विहितः, अविहितः। अतः षष्ठी कारकं न भवति इति अत्र लिखितमस्ति। कारकादिषु अविहितः सम्बन्धार्थे विहिता षष्ठी कारक विभक्तिरिति नोच्यते। सम्बन्धार्थे विहिता षष्ठी अयोध्यायाः अस्ति खलु, तस्य सम्बन्धः राजा इति अस्ति, तस्य सः सम्बन्धार्थ उपयुज्यते। अतः सम्बन्धार्थे विहिताः षष्ठी कारकविभक्तिः इति नोच्यते। सम्बन्धकारकः स कारकविभक्ति न भवति। प्रायः कारकार्थः विभक्त्यार्थः इति व्यवह्रियन्ते। कारकार्थः विभक्त्यार्थः, कारकार्थः तत् क्रियार्थः नास्ति, कारकार्थः विभक्ति अस्तु, कारकार्थः विभक्त्यार्थः इति व्यवह्रन्ते। अस्तु, प्रथमा विभक्ति। अत्र विभक्त्यार्थः अस्ति, कारकप्रकरणं नास्ति। एतत् विभक्त्यार्थम् अत्र दत्तमस्ति। विभक्तिम् उद्दिश्य के सूत्राणि उपयुज्यन्ते तस्य अत्र व्याख्यानं कृतमस्ति अस्मिन् पाठे। अस्तु, प्रथमा विभक्ति पाणिनेः सूत्रं यदा भवान् पश्यति चेत् तत्र कारकप्रकरणम् अपि च विभक्तिप्रकरणम्, अविभक्त्यार्थसूत्राणि भिन्नमस्ति, अपि च कारकार्थसूत्राणि भिन्नानि सन्ति। अस्तु, प्रथमसूत्रम् अस्ति, प्रथमाविभक्त्यर्थे प्रथमसूत्रम् अस्ति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा। पुनरेकवारं पठामि। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा। अत्र सूत्रस्य अर्थः एवं भवति। प्रातिपदिकार्थमात्रे लिङ्गमात्राधिक्ये परिमाणमात्रे संख्यामात्रे च प्रथमा स्यात्। प्रथमा इत्युक्ते का अत्र कर्तृकारकं प्रथमा स्यात्। तत्र यस्मिन् प्रातिपदिके उच्चार्यते यस्यार्थस्य नियमेन भानं सः प्रातिपदिकार्थाधिक्ये। अत्र यस्मिन् शब्दस्य उच्चारणमात्रेण प्रातिपदिकस्य अर्थः भानं भवति, अपि च तस्य लिङ्गम्, अपि च वचनम्, अपि च परिमाणम् इत्युक्ते क्वाण्टिटि, परिमाणं क्वाण्टिटि, लिङ्गं, वचनम्, अपि च परिमाणं तेषां भानं भवति। यस्मिन् शब्दस्य उच्चारणमात्रेण तस्य अर्थस्य ज्ञानं भवति, लिङ्गस्य ज्ञानं भवति, वचनस्य ज्ञानं भवति, अपि च परिमाण क्वाण्टिटि तस्य भानं भवति, तस्य प्रथमा संज्ञा भवति कारक, प्रथमा विभक्ति। अस्तु, अत्र अस्मिन् वृत्ति दत्तमस्ति खलु, तस्य अग्रे विवरणमपि दत्तमस्ति। पठामः। उदाहरणे उच्चै नीचै कृष्णः श्रीः ज्ञानम् उच्चैः इत्युच्चार्यते। उच्च अधिकरणस्य अर्थस्य नियमेन भानात् सह प्रातिपदिकार्थम्। यदा उच्चैः इति उच्यते तर्हि झटिति मनसि भानं भवति, तस्य अर्थस्य अवगमनं भवति। उच्चैः इत्युक्ते किम्? उच्चैः यस्य उच्चारणं भवति चेत् उच्च अधिकरणस्य अर्थस्य नियमेन भानः भवति। तस्य पदस्य उच्चारणमात्रेण तस्य भानं भवति, अर्थं स्फुरति, मनसि स्फुरति। तेषां
तेषां प्रातिपदिकानां प्रथमा इति संज्ञा भवति। अस्तु, प्रातिपदिकार्थे उच्चे इति अस्मात् प्रथमा विभक्तिः भवति। द्वितीयबिन्दुः अस्ति लिङ्गमात्रे। उदाहरणं अत्र पश्यतु, उच्चैः नीचैः तेषाम् अन्यत् लिङ्गं नास्ति। अपि च कृष्णः अस्ति खलु, तस्य नित्य पुल्लिङ्गं भवति। श्रीः इति अस्ति खलु, तस्य नित्यं स्त्रीलिङ्गं भवति। ज्ञानम् अस्ति खलु, तस्य नित्यं नपुंसकलिङ्गं भवति। अत्र लिङ्गस्य विवरणं नास्ति, अर्थस्य विवरणं भवति। उच्चैः नीचैः कृष्णः इति कोऽपि वदति चेत् झटिति मनसि भानं भवति, एषः कृष्णस्य अर्थः मनसि भवति। अस्तु, लिङ्गमात्रे अत्र द्वितीयबिन्दुं पश्यामः। लिङ्गमात्रे उदाहरणे तटः, तटी, तटम् इत्यर्थ तत्र तीररूपार्थं तीरः इति तीरः अस्ति खलु, तस्य तटः इति उच्यते। तर्हि तटः शब्दः सर्वे वचनेषु सर्वे पुरुषेषु सर्वे लिङ्गेषु भवति। तटः पुल्लिङ्गे, तटी स्त्रीलिङ्गे, तटम् इति नपुंसकलिङ्गे, सर्वे लिङ्गेषु भवति। अतः तटी इति वदामः चेत् झटिति तटस्यापि अवगमनं भवति, तस्य लिङ्गस्यापि अवगमनं भवति। अतः एव अत्र दत्तमस्ति प्रातिपदिकार्थलिङ्गं। प्रातिपदिकार्थस्यापि अर्थः भवति, लिङ्गस्यापि अर्थं भवति। तटः, तटी, तटम् इत्यर्थः तीररूपार्थः। तदधिकं पुंसत्वादिलिङ्गं प्रतीयते इति कृत्वा लिङ्गमात्राधिक्ये इदम् उदाहरणं। तस्मात् तटशब्दात् प्रथमविभक्तिः भवति। अत्र तटम् इति वदति, तर्हि तटस्य इत्युक्ते प्रातिपदिकस्यापि अर्थं भवति, तस्य लिङ्गस्यापि तत्तु नपुंसकलिङ्गे अस्ति, तस्यापि अर्थस्य अवगमनं भवति। एवमेव तृतीयबिन्दुः पश्यामः। परिमाणमात्रे उदाहरणे तत्र परिमाण इत्युक्ते क्वांटिटी। द्रोणो व्रीहिः, द्रोणः इत्यर्थः परिमाणविशेषः, पात्रविशेषः। द्रोಣ ಅಂತಂದರೆ ಒಂದು ಪಾತ್ರೆ, ವ್ರೀಹಿ ಅಂದರೆ ಧಾನ್ಯ, ಒಂದು ಪಾತ್ರೆ ತುಂಬ ಧಾನ್ಯ ಅಥವಾ ದ್ರೋಣ ಇತ್ಯುಕ್ತೆ ಪರಿಮಾಣ ವಿಶೇಷ, ಅದು ಮೆಜರ್ಮೆಂಟ್, ಅದೊಂದು ಒಂದು ಗೋಣಿ ಧಾನ್ಯ ಅಂತೀವಲ್ಲ, ಅಥವಾ ದ್ರೋಣ ಅಂತಂದರೆ ಒಂದು ಪಾತ್ರೆ ತುಂಬ ಧಾನ್ಯ। द्रोणो व्रीहि इत्युक्ते द्रोणस्य परिमाणविशेषः पात्रविशेषरूपः पदार्थापेक्षया अधिको भासते। द्रोणो व्रीहि ಅಂತಂದರೆ अतः द्रोणशब्दात् भवति प्रथमा विभक्तिः। द्रोणो व्रीहि, द्रोणः अत्र द्रोणः इति सः परिमाणस्य बोधनं करोति, परिमाणस्य बोधनं करोति द्रोणः, अतः तस्यापि प्रथमा भवति। अस्तु, उदाहरणार्थ सूत्रे वचनमिति पदं संख्या इत्यर्थे वचनमात्रे प्रयुक्तम् एक द्वि बहु इति शब्देभ्यः एकत्वादिसंख्या बोध्यते। एक द्वि बहु एतेषां शब्दानाम् उपयोगेन संख्यत्वः बोध्यते। उक्तार्थानां प्रयोगः इति नियमानुसारं प्रातिपदिकानाम् एतेषां सुबुत्पत्तिः न स्यात्। ಅದರಲ್ಲಿ ಏಕ ದ್ವಿ ಉಳಿದ ಸುಬಂತಗಳನ್ನು ಇಲ್ಲಿ ಜೋಡಿಸಲಿಕ್ಕಾಗಲಿಕ್ಕಿಲ್ಲ, ಸುಬುತ್ಪತ್ತಿ ನ ಸ್ಯಾತ್, ತದಾ ಪದತ್ವಂ ನ ಸಿದ್ಧೇತ್. ಸುಬುತ್ಪತ್ತಿ ಅಂದರೆ ಸುಬಂತಗಳನ್ನು ಇಲ್ಲಿ ಜೋಡಿಸಲಿಕ್ಕೆ ಸಾಧ್ಯ ಆಗಲಿಕ್ಕಿಲ್ಲ. ಏಕ ದ್ವೇ ಬಹು ಇತಿ ಶಬ್ದಾನಾಂ ಸಹ
ಸುಬುತ್ಪತ್ತಿः न ಸ್ಯಾತ್ ಅತಃ ಪದತ್ವಂ ನ ಸಿದ್ಧೇತ್ ಅತಃ ಆದ್ದರಿಂದ ಇವುಗಳಿಗೆ ಪದತ್ವ ಸಿಗಲಿಕ್ಕಿಲ್ಲ ಪದಂ ಏವ ತತ್ರ ಉಪಯೋಗಂ ಕುರ್ಯಾತ್ ಇತಿ ಅಸ್ತಿ ಖಲು ಅತಃ ತದಾ ತಸ್ಯ ಅಪ್ರಯೋಗಃ ಸ್ಯಾತ್ ತತ್ಕಾರಣ ತದ್ವಾರಣಾಯ ವಚನಮಿತಿ ಸೂತ್ರೇ ಪ್ರಯುಕ್ತಂ ಈ ಪದಗಳಿಗೂ ಕೂಡ ಪ್ರಥಮ ವಿಭಕ್ತಿ ಕೊಟ್ಟಿರೋದ್ರಿಂದ ಈ ಸೂತ್ರದಲ್ಲಿ ಹೇಳಿರೋದ್ರಿಂದ ಅವುಗಳಿಗೂ ಕೂಡ ವಚನಗಳಿಗೂ ಕೂಡ ಪ್ರಥಮ ವಿಭಕ್ತಿ ಬರುತ್ತೆ ಅಂತ ತೇನ ಪದ ಸಾಧುತ್ವಾರ್ಥಂ ಏಭ್ಯಃ ಸಂಖ್ಯಾವಾಚಕೇಭ್ಯಃ ಶಬ್ದೇಭ್ಯಃ ಪ್ರಥಮ ವಿಭಕ್ತಿರ್ಭವತಿ ಏತೆ ಶಬ್ದಾः सन्ति खलु एक द्वे बहु तेषां कृते तेषाम् अपि प्रथमा विभक्तिः भवेयुः अतः वचनमात्रे इति अत्र सूत्रे उक्तमस्ति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा अत्र प्रातिपदिकार्थमात्रे लिङ्गमात्रे परिमाणमात्रे अपि च वचनमात्रे प्रथमा विभक्ति भवति अस्तु अग्रिमसूत्रमस्ति संबोधने च इत्युक्ते समुच्चयार्थं प्रातिपदिकार्थ लिंग परिमाण वचन एतेषां कृते प्रथमा भवति अपि च संबोधनार्थे अपि भवति प्रथमा भवति इति अस्य अर्थः संबोधने च इत्युक्ते समुच्चयार्थं पूर्वसूत्र अस्ति खलु तस्मात् प्रथमा अस्ति खलु तस्यापि अत्र अवगमनं भवति संबोधने अपि वृत्तिः अस्ति खलु पश्यतु तत्र वृत्तिः संबोधनेधिके गम्येपि प्रथमा स्यात् संबोधनार्थमपि प्रथमा विभक्ति एव उपयुज्यते हे राम मां पाहि उदाहरणमस्ति हे राम मां पाहि अत्र दशरथस्य ज्येष्ठपुत्रः इति प्रातिपदिकार्थापेक्षया रामः इत्युक्ते किं रामः इत्युक्ते झटिति अवगमनं भवति दशरथस्य पुत्र राम किन्तु अत्र प्रातिपदिकार्थस्य अपेक्षा नास्ति अत्र कस्य अपेक्षा अस्ति संबोधनस्य अर्थः गम्यते संबुद्ध्यर्थः गम्यते अतः अनेन रामशब्दात् प्रथमा विभक्तिर्भवति अतः रामशब्दात् प्रथमा विभक्तिः भवति एवं प्रथमा विभक्तिः कर्त्रार्थे अपि च संबोधनार्थे उपयोक्तुं शक्नुमः अस्तु द्वितीया विभक्ति कर्तुरीप्सिततमं कर्म प्रथमसूत्र अस्ति कर्तुरीप्सिततमं कर्म इत्युक्ते किम् ईप्सिततमं wanted most whatever the kartra wanted to achieve the most karturipsitatamam karma kartuhu kriyeya aptum ishtatamam karyam karma samnyam syat kartuhu kriyeya aptum kartuhu kriyeya ante kriya iti kriya asya व्यापारः इति अपि उच्यते व्यापार अपि च फल क्रिया इत्युक्ते व्यापार अपि च फलः फलम् अपि अस्ति क्रियायाः करणमस्ति क्रियायाः व्यापारः किमर्थं भवति फलार्थं भवति क्रिया अपि च फलः वाट् एवर् यु डू इस् क्रिया वाट् एवर् इस् अचीव्ड बै द क्रिया इस् फलम् अस्तु क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञा स्यात् अत्र उदाहरणं दत्तमस्ति गुरुं भजति अत्र शिष्यः कर्ता शिष्य भजति कं भजति गुरुं भजति तद्भक्ति क्रिया प्रीत्यनुकूलव्यापाररूपा भजति इति व्यापारः अस्ति तया क्रियया आप्तुं संबद्धुम् इष्टतमम् इच्छोद्देश्यं गुरुपदार्थरूपं कारकं तस्य कर्मसंज्ञा भवति कं भजति गुरुं भजति
इष्टतमम् अस्ति, इष्टतम उद्देश्यम् अस्ति, गुरुपदार्थरूपं कारकम् अस्ति, तस्य कर्मसंज्ञा भवति। अस्तु। अकथितञ्च अग्रिमं सूत्रमस्ति। अकथितञ्च इत्युक्ते किं? वृत्तिः अत्र दत्तमस्ति। अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। अत्र गोम् अत्र उदाहरणं पश्यति तर्हि एतस्य वृत्तेः अवगमनं भवति। गों दोग्ति पयः, गां दोग्ति पयः। ದನದ ಹಾಲನ್ನು ಹಾಲು ಕರಿಯೋದು ಇದೆಯಲ್ಲ, ದೋಗ್ತಿ ಇತ್ಯುಕ್ತೆ ಹಾಲು ಕರಿಯೋದು. ಪಯಃ ಇತ್ಯುಕ್ತೆ ಹಾಲು. ದೋಗ್ತಿ ಅಂದರೆ ದೋಗ್ತಿ ಅಂತಂದರೆ ಹಾಲನ್ನು ಕರಿಯೋದು. ಗಾಂ ದೋಗ್ತಿ ಪಯಃ, ದನದ ಹಾಲನ್ನು ತೆಗೆದಿದ್ದು. तदेव वाक्यमस्ति। अस्य विश्लेषणम् अत्र पश्यतु। अत्र पयसो विश्लेषणं गोपदार्थात् भवति इति कृत्वा तत् अपादानकारकं, किन्तु अपादानस्य अविवक्षा। ಹಾಲನ್ನು ಎಲ್ಲಿಂದ ಕರೆದಿದ್ದು? ದನದಿಂದ ಕರೆದಿದ್ದು. ಅಲ್ಲಿ ದನದಿಂದ ಅಪಾದಾನ ಆಗಬೇಕಲ್ವಾ, ಪಂಚಮಿ ವಿಭಕ್ತಿ ಆಗಬೇಕು. ದನದಿಂದ ಹಾಲನ್ನು ಸೆಪರೇಟ್ ಮಾಡೋದು ಪಂಚಮಿ ಆಗಬೇಕು. ಕಿಂತು ಅತ್ರ ವಿವಕ್ಷಾ ನಾಸ್ತಿ. ವಿವಕ್ಷಾ ಇತ್ಯುಕ್ತೆ ವಕ್ತುಂ ಇಚ್ಛಾ, ವಕ್ತುಃ ಇಚ್ಛಾ. ದನದಿಂದ ಹಾಲನ್ನು ತೆಗೆದ್ರು ಅಂತ ನಾನು ಹೇಳಲಿಕ್ಕೆ ಇಚ್ಛೆ ಪಡೋದಿಲ್ಲ. ದನದ ಹಾಲನ್ನು ತೆಗೆದಿರೋ ಆ ರೀತಿ. ಅಪಾದಾನಸ್ಯ ವಿವಕ್ಷಾ ಅತ್ರ ನಾಸ್ತಿ. ಅಪಾದಾನಸ್ಯ ವಿವಕ್ಷಾ अस्ति चेत् गोः दोग्ति पयः इति अहं वक्तुं शक्नोमि। अपादानस्य अविवक्षा तथा च गोः पयः इत्यर्थ संबद्धे षष्ठी. ಈ ದನದ ಹಾಲನ್ನು ತೆಗೆದಿದ್ದು ಅಲ್ಲಿ ದನದಿಂದ ಹಾಲನ್ನು ತೆಗೆದ್ರು ಅಥವಾ ದನದ ಹಾಲನ್ನು ತೆಗೆದ್ರು, ಅಲ್ಲಿ ಷಷ್ಠಿ ವಿಭಕ್ತಿ ಕೂಡ ಯೂಸ್ ಮಾಡ್ಬೋದು. ದನದ ಹಾಲು ಯಾರ್ದು? ದನದ್ದು. ಸಂಬಂಧ ಇದೆ ಅಲ್ಲಿ, ಸಂಬಂಧ ಅಪಿ ಅಸ್ತಿ. कस्य पयः अस्ति? कस्य पयसः अस्ति? गोः पयः अस्ति. सम्बन्धम् अपि उपयोक्तुं शक्नुमः, अपादानमपि उपयोक्तुं शक्नुमः. किन्तु अत्र अपादानस्य विवक्षा नास्ति. अपादानस्य अविवक्षा अस्ति. अतः इत्यत्र सम्बन्धे षष्ठी उपयोक्तुं शक्नुमः. द्रवद्रव्यसम्बन्धे सामान्यः षष्ठिः प्राप्नोति. सम्बन्धस्य विवक्षा न वर्तते. सम्बन्धस्य विवक्षा अपि नास्ति अत्र. अतः षष्ठी निरासे द्वितीया भवति. षष्ठिಯ ಬದಲಿಗೆ ಇಲ್ಲಿ ದ್ವಿತೀಯ ಮಾಡ್ಬೋದು ಅಂತ. तस्य अविवक्षायाम् अनेन कर्मसंज्ञा भवति. अतिप्रसङ्गवारणार्थं धातूनां ಪರಿಗಣನಾ ಕೃತಾಃ. ಇಲ್ಲಿ ಈ ಕೆಲವು ಧಾತುಗಳು ಬಂದಾಗಲೇ ಈ ರೀತಿ ಆಗೋದು. ಕೆಲವು ಧಾತುಗಳು, ಒಂದು 16 ಧಾತುಗಳನ್ನು ಕೊಟ್ಟಿದ್ದಾರೆ ಇಲ್ಲಿ. ಈ ಧಾತುಗಳು ಇದ್ದಾವಾಗ ಈ ಷಷ್ಠಿ ಅಥವಾ ಪಂಚಮಿ ಬದಲು ದ್ವಿತೀಯ ಗಾಂ ದೋಗ್ತಿ ಪಯಃ ಅಂತ ಯೂಸ್ ಮಾಡ್ತಾರೆ. ಆ ಧಾತುಗಳು ಯಾವುದು? ತದ್ಯಥ, ತತ್ ಅಥ, ತತ್ ಯಥ. ಅತ್ರ ಧಾತೂನಾಂ धातोः दत्तमस्ति, धातवः दत्तमस्ति. अत्र पश्यतु, दुह् धातुः अस्ति. दोग्ति, दुह्, दोहनं करोति, दुह्. याच्, याचति. पच्, याच्, पच्. दण्ड्, रुधि, प्रच्छि, ची, भ्रू, शासु, झि, मत्, मुष्. एते 12 धातवः सन्ति अत्र. दुह्, याच्, पच्, दण्ड्, रुद्, प्राचि, ची, भ्रू, शास्, जी, मत्, मुष्, मुष्णाम्. एतेषां धातूनां
उपयोगं यदा कुर्मः तत्र एवं भवति, द्वितीया भवति। गां दोग्धि पयः, तण्डुलान् पचति, पच धातु अपि अत्र अस्ति खलु, तण्डुलान् पचति, अत्रापि द्वितीया भवति, तण्डुलान् पचति। एवं एते धातवः यद्यपि उपयोगं कुर्मः तत्र एवं भवति। अपि च अन्ये चत्वारः धातवः सन्ति। कर्मयुक्तस्य आदकथितं तया स्यात् नि र कृष् वहां, नि र कृष् वहां, एते धातवः अपि तेषाम् उपयोगं यदा भवति तदा अपि एवं भवति। गां दोग्धि पयम्, एवमेव द्वितीया विभक्ति आगच्छति। उपरि निर्दिष्टेष्वर्थेषु विद्यमानानां धातूनां प्रयोगे अपादानादिविवक्षा यस्य नास्ति तस्य कर्मसंज्ञा भवति इति ज्ञेयम्। एतेषां धातूनाम् उपयोगं यदा कुर्मः, यदा अपादानस्य विवेक्षा नास्ति, ಅಪಾದಾನ ಅದನ್ನು ಪಂಚಮಿ ವಿಭಕ್ತಿಯನ್ನು ಯೂಸ್ ಮಾಡುವಂಥ ಅಥವಾ ತಸ್ಯ ಉಪಯೋಗಂ ಕರ್ತುಂ ವಿವಕ್ಷಾ वक्तुम् इच्छा नास्ति तदा द्वितीया विभक्ति भवति। एवं अस्य सूत्रस्य अर्थः भवति अकथितं च। अस्तु, कर्मणि द्वितीया विधिसूत्रमस्ति। कर्मणि द्वितीया यस्य पदस्य अनुक्ते कर्मणि द्वितीया स्यात्, अनुक्ते अभिहिते तो कर्मादौ प्रथमा एव भवति। अभिहिते इत्युक्ते किम्? अभिहित इत्युक्ते क्रियापदेन अभिहितः अस्ति चेत् तस्य प्रथमा एव भवति। क्रियापदेन अनभिहितः अस्ति तदा कर्मणि द्वितीया भवति। गुरुं भजति चैत्रः, उदाहरणं पश्यतु। गुरुं भजति चैत्रः, अत्र ति इत्याख्यातप्रत्ययेन कर्ता चैत्रः अभिहितः। भजति कः भजति? चैत्रः भजति। भजति ಅಂದರೆ ಭಜತಿ ಈ ಕ್ರಿಯಾಪದ ಇದೆಯಲ್ಲ, ಅದು ಯಾರು? ಭಜತಿ ಅನ್ನೋ ಕ್ರಿಯಾಪದ ಯಾರನ್ನು ಸೂಚಿಸುತ್ತೆ? ಚೈತ್ರನನ್ನು ಸೂಚಿಸುತ್ತೆ, ಅದು ಗುರುವನ್ನು ಸೂಚಿಸೋದಿಲ್ಲ. ಆದ್ದರಿಂದ ಚೈತ್ರಃ ಅಭಿಹಿತಃ, ಗುರುಃ ಅನುಕ್ತಃ ಅನಭಿಹಿತಃ। ಅನುಕ್ತೆ ಕರ್ಮಣಿ ದ್ವಿತೀಯಾ ಸ್ಯಾತ್, ಅಭಿಹಿತೆ ತು कर्मादौ प्रथमा एव भवति। अस्तु, अत्र इत्याख्यातप्रत्ययेन कर्ता चैत्रो अभिहितः न तु कर्मः इति कृत्वा कर्मसंज्ञकात् गुरुशब्दात् द्वितीया विभक्तिः। ಇಲ್ಲಿ ಗುರುವಿಗೆ ಭಜತಿ ಅಂದರೆ, ಭಜತಿ ಕ್ರಿಯಾಪದ ಯಾರನ್ನು ನಿರ್ದೇಶಿಸುತ್ತೆ? ಚೈತ್ರನನ್ನು ತೋರಿಸುತ್ತೆ। ಚೈತ್ರಃ ಭಜತಿ, ಗುರು ಭಜತಿ ವಾ? ಗುರುಃ ಅನಭಿಹಿತಃ ಅನುಕ್ತಃ, ಅನುಕ್ತೆ ಗುರುಃ अस्ति खलु, तस्य द्वितीया भवति। गुरुं भजति चैत्रः, एवं भवति। अस्तु, तृतीया विभक्ति सूत्रमस्ति स्वतन्त्रः कर्ता। स्वतन्त्रः कर्ता, कर्तृकारकस्य संज्ञासूत्रमस्ति अत्र। क्रियायां स्वतन्त्रेण विवक्षितोऽर्थः कर्ता स्यात्। क्रियायाः स्वतन्त्ररूपेण विवक्षितः अर्थः अस्ति क्रिया। स्वतन्त्ररूपेण यः करोति क्रियां सः कर्ता भवति। अत्र चैत्रः तण्डुलं पचति, चैत्रः तण्डुलं पचति। अत्र पाकरूपायां क्रियायां विक्लत्ति अनुकूल व्यापाररूपायां स्वतंत्रेण विवक्षितः चैत्रः कर्तृसंज्ञकः स्यात्। ಇಲ್ಲಿ ಯಾರು
ಪಚತಿ ಅಂತಂದರೆ ಅಡುಗೆ ಮಾಡೋದು. ಚೈತ್ರ ಪಚತಿ, ಚೈತ್ರ ತಂಡೂಲಂ ಪಚತಿ. ಪಚನಕ್ರಿಯಾ ಅಸ್ತಿ ಖಲು. ಪಚನಕ್ರಿಯಾಯಾಂ ವಿಕ್ಲತಿ ಅನುಕೂಲ ವ್ಯಾಪಾರ. ವಿಕ್ಲತಿ ಅಂದರೆ ಸಾಫ್ಟನಿಂಗ್ ಆಫ್ ದ ತಂದೂಲ. ಅಕ್ಕಿಯನ್ನು ಸಾಫ್ಟ್ ಆಗುತ್ತಲ್ಲ ಕುಕ್ ಮಾಡುವಾಗ, ಆ ವಿಕ್ಲತಿ ಅನುಕೂಲ ವ್ಯಾಪಾರ. ಈ ಮಾಡುವಂತಹ ಇಡೀ ಕ್ರಿಯೆಯನ್ನು ಯಾರು ಮಾಡೋದು? ಸ್ವತಂತ್ರೇಣ ವಿವಕ್ಷಿತ. ಮಾಡುವಂಥವನು ವಿವಕ್ಷ ಕಸ್ಯ ಅಸ್ತಿ ಅತ್ರ ಚೈತ್ರ. ಚೈತ್ರ ಇತಿ ಶಬ್ದ ಅಸ್ತಿ ಖಲು. ತಸ್ಯ ವಿವಕ್ಷ ಅಸ್ತಿ. ಸಹ ಕರ್ತೃಸಂಜ್ಞಾ ಭವತಿ. ಸ್ವತಂತ್ರ ಕರ್ತ. ಧಾತ್ವರ್ಥ ವ್ಯಾಪಾರಾಶ್ರಯ ಕರ್ತ. ಧಾತ್ವರ್ಥ ವ್ಯಾಪಾರಾಶ್ರಯ. ಧಾತು ಅರ್ಥ ಯಾವುದು? ಪಚತಿ. ಆ ಪಚತಿ ಅನ್ನುವ ಅರ್ಥದ ವ್ಯಾಪಾರದ ಆಶ್ರಯ ಯಾರು? ಚೈತ್ರ. ಧಾತ್ವರ್ಥ ವ್ಯಾಪಾರಾಶ್ರಯ ಕರ್ತ. ಸ್ಥಾಲಿ ಪಚತಿ, ಅಗ್ನಿ ಪಚತಿ ಇತ್ಯಾದೌ ಸ್ಥಾಲ್ಯಾದಿಷು ತಥಾ ಕರ್ತೃವಿವಕ್ಷಾ ಅಸ್ತಿ ಇತಿ ಸ್ಥಾಲ್ಯಾದೀನಾಮಪಿ ಕರ್ತೃಸಂಜ್ಞಾ ಭವತಿ ಇತಿ ಧ್ಯೇಯಂ. ಅದರಿಂದ ನೀವು ಹೇಳುವಾಗ ಯಾರು ಅಡುಗೆ ಮಾಡ್ತಿರೋದು? ಚೈತ್ರ ಅಡುಗೆ ಮಾಡ್ತಿರೋದು, ಅದು ಹಾಗೂ ಹೇಳ್ಬೋದು. ನಿಮ್ಮ ವಿವಕ್ಷ ಅಥವಾ ನೀವು ಏನು ಹೇಳಲಿಕ್ಕೆ ಇಚ್ಛೆ ಪಡ್ತೀರಿ ಅದರ ಮೇಲೆ ಹೋಗುತ್ತೆ. ಚೈತ್ರ ಪಚತಿ ಆದ್ದರಿಂದ ಚೈತ್ರನಿಗೂ ಕೂಡ ನೀವು ಇಲ್ಲಿ ಕರ್ತೃಸಂಜ್ಞಾ ಕೊಡ್ಬೋದು. ಅಥವಾ ಥಾಲಿ ಪಚತಿ, ಎಲ್ಲಿ ಅಡುಗೆ ಮಾಡೋದು? ಥಾಲಿ, ಅಲ್ಲಿ ಥಾಲಿ ಅಂತಂದರೆ ಪಾತ್ರೆಯಲ್ಲೇ ತಾನೇ ಕುಕ್ ಮಾಡೋದು. ನೀವು ಹೇಳಲಿಕ್ಕೆ ಏನು ಬಯಸ್ತೀರಿ ಅದರ ಮೇಲೆ. ಅಗ್ನಿ ಪಚತಿ, ಯಾರು ಅದನ್ನು ಅಕ್ಕಿಯನ್ನು ಯಾರು ಕುಕ್ ಮಾಡ್ತಾ ಇರೋದು? ಚೈತ್ರ ಪಚತಿ ಅಂತಲೂ ಹೇಳ್ಬೋದು, ಸ್ಥಾಲಿ ಪಚತಿ ಅಂತಲೂ ಹೇಳ್ಬೋದು, ಅಥವಾ ಅಗ್ನಿ ಪಚತಿ ಅಂತಲೂ ಹೇಳ್ಬೋದು. ನಿಮ್ಮ ವಿವಕ್ಷ ಅಥವಾ ವಕ್ತುಂ ಇಚ್ಛಾ ಕಹ ಅಸ್ತಿ ತಸ್ಯ ಉಪರಿ ಅಸ್ತಿ. ಅತಃ ಚೈತ್ರಸ್ಯ ಅಪಿ ಕರ್ತೃಸಂಜ್ಞಾ ಭವಿತುಮರ್ಹತಿ, ಅಗ್ನೇಃ ಅಪಿ ಕರ್ತೃಸಂಜ್ಞಾ ಭವಿತುಮರ್ಹತಿ. ಭವಾನ್ ಕಿಂ ವಕ್ತುಂ ಇಚ್ಛತಿ ತಸ್ಯ ಉಪರಿ ಆಧಾರಿತ ಅಸ್ತಿ. ಭವಾನ್ ಚೈತ್ರಃ ಪಚತಿ ಇತಿ ವಕ್ತುಂ ಇಚ್ಛತಿ ಚೇತ್ ಚೈತ್ರಸ್ಯ ಕರ್ತೃಸಂಜ್ಞಾ ಭವತಿ. ಸ್ವತಂತ್ರरूपेण ಯಃ ಕರೋತಿ ಸಹ ಕರ್ತ ಅಸ್ತಿ ಇತಿ ಅಸ್ಯ ಸೂತ್ರಸ್ಯ ಅರ್ಥಃ. ಅಸ್ತು. ಸಾಧಕತಮಂ ಕರಣಂ ಅಸ್ಯ ವೃತ್ತಿಃ ಅಸ್ತಿ ಕ್ರಿಯಾಸಿದ್ಧೌ ಪ್ರಕೃಷ್ಟೋಪಕಾರಕಂ ಕಾರಕಂ ಕರಣಸಂಜ್ಞಂ ಸ್ಯಾತ್. ಯದ್ವ್ಯಾಪಾರ ವ್ಯವಧಾನೇನ ಕ್ರಿಯಾಫಲ ನಿಷ್ಪತ್ತಿ ತತ್ ಪ್ರಕೃಷ್ಟಂ. ಈಗ ಅತ್ರ ಉದಾಹರಣಂ ದತ್ತಮಸ್ತಿ. ಸಾಧಕತಮಂ ಕರ್ಣಸಂಜ್ಞಾ ವಿಧಾಯಕಸೂತ್ರಮಸ್ತಿ. ಕರ್ಣ ಅಂತಂದರೆ ಏನು? ಕರ್ಣಸಂಜ್ಞಾ ತಸ್ಯ ವಿಧಾಯಕಸೂತ್ರಮಸ್ತಿ. ಸಾಧಕತಮಂ, ಕೊನೆಗೆ ಆ ಕಾರ್ಯವನ್ನು ಸಾಧಿಸಿದಂತಹ ಸಾಧಕತಮಂ. ತಮ ಪ್ರತ್ಯಯ ಇಲ್ಲಿ. ಸಾಧಕತಮಂ ಕರಣಂ, ಕೊನೆಗೆ ಆ ಕಾರ್ಯವನ್ನು ಸಾಧಿಸಿದ್ಯಾರು ಅದಕ್ಕೆ ನಿಮಗೆ ಕರಣ ಸಂಜ್ಞೆ ಬರುತ್ತೆ. ಯದ್ವ್ಯಾಪಾರ ವ್ಯವಧಾನೇನ ಕ್ರಿಯಾಫಲ ನಿಷ್ಪತ್ತಿ ತತ್ ಪ್ರಕೃಷ್ಟಂ. ಕೊನೆಗೆ ಸಾಧಿಸಿದಂಥದ್ದು. ಅಥವಾ ಈಗ ರಾಮೇಣ, ಇಲ್ಲಿ ಉದಾಹರಣೆ ಕೊಟ್ಟಿದ್ದಾರೆ ನೋಡಿ. ರಾಮೇಣ ಬಾಣೇನ ಹತೋ ವಾಲಿ. ಅತ್ರ ರಾಮೇಣ ಬಾಣೇನ, ಇಲ್ಲಿ ಎರಡು ಕೂಡ ನಿಮಗೆ ತೃತೀಯ ವಿಭಕ್ತಿಯಲ್ಲಿ ಸಿಗುತ್ತೆ. ಆದರೆ ಕರ್ಣ ಸಂಜ್ಞೆ ಯಾರಿಗಿದೆ ಇಲ್ಲಿ ರಾಮ ಕರ್ತೃ ಆಗುತ್ತಾನೆ. ಬಾಣ ಕರ್ಣ ಸಂಜ್ಞೆ ಬರುತ್ತೆ ಅಲ್ಲಿಗೆ. ರಾಮೇಣ ತೃತೀಯ ವಿಭಕ್ತಿಯಮಸ್ತಿ ತಥಾಪಿ ಅತ್ರ ತಸ್ಯ ಕರ್ತೃಸಂಜ್ಞಾ ಭವತಿ. ರಾಮೇಣ ಬಾಣೇನ ಹತೋ ವಾಲಿ ಏತತ್ತು अस्ति कर्मणि प्रयोगः अस्ति. अत्र कर्तृसंज्ञा अस्ति रामेण इति पदेन सह, किन्तु अत्र रामः कर्ता अस्ति, किन्तु यः तृतीयविभक्तिं प्राप्नोति. अत्र बाणः अस्ति खलु, तदेव करणं.
वालिः हतः केन हतः बाणेन हतः रामस्य बाणेन हतः अत्र बाणस्य कर्णसंज्ञा भवति व्यापारव्यवधानेन क्रियाफलनिष्पत्तिः प्रकृष्टतमं तत् ಪ್ರಕೃಷ್ಟಂ ಸಾಧಕತಮಂ ಕರಣಂ ಅಂತಂದರೆ ಕೊನೆಯಲ್ಲಿ ಆ ಕಾರ್ಯವನ್ನು ಸಾಧಿಸಿದಂಥ ಬಾಣ ಅಲ್ವಾ. ಬಾಣದಿಂದ ಬಾಣ ತಾಗಿ ವಾಲಿ ಸತ್ತಿದ್ದು. ಆದ್ದರಿಂದ ಬಾಣಕ್ಕೆ ನಿಮ್ಮ ಕರ್ಣ ಸಂಜ್ಞಾ ಬರುತ್ತೆ. ರಾಮನಿಗೆ ಇಲ್ಲಿ ಕರ್ತೃ ಸಂಜ್ಞಾ ಬರುತ್ತೆ. ಅಸ್ತು ಅತ್ರ ವಾಲಿನಃ ಪ್ರಾಣವಿಯೋಗರೂಪಂ ವಾಲಿಯ ಪ್ರಾಣವಿಯೋಗ ಯಾವುದರಿಂದ ಆಯಿತು? ತಸ್ಯ ಫಲಂ ವಾಲಿಯ ಪ್ರಾಣವಿಯೋಗ ಅದು ಫಲ. ಬಾಣಪ್ರಯೋಗ ವ್ಯವಧಾನೇನ ಭವತಿ ಇತಿ ಬಾಣಸ್ಯ ಕರ್ಣತ್ವಂ. ಅದು ಬಾಣ ತಾಗಿ ಫಲ ಸಿಕ್ಕಿದ್ದು. ಫಲ ಅಂದರೆ ಯಾವುದಿರಲಿ, ವಾಲಿಯ ವಧೆ, ವಾಲಿಯ ಪ್ರಾಣ ಹೋಗೋದು ಅದು ಫಲಂ. ಬಾಣ ತಾಗೋದು ಅದು ವ್ಯಾಪಾರ. ವ್ಯಾಪಾರ ಮತ್ತು ಫಲ ಇದನ್ನು ಅರ್ಥ ಮಾಡ್ಕೋಬೇಕು. ವ್ಯಾಪಾರ ಯಾವುದು? ಬಾಣ ಹೋಗಿ ತಾಗೋದಿದೆಯಲ್ಲ ಅದು ವ್ಯಾಪಾರ. ವಾಲಿಯ ವಧೆ, ವಾಲಿ ಸಾಯೋದು, ಬಾಣ ತಾಗಿ ವಾಲಿ ಸಾಯೋದು ಅದು ಫಲ. ಈ ಫಲ ಸಿಗೋದಕ್ಕೆ ಪ್ರಕೃಷ್ಟತಮ ಅಥವಾ ಸಾಧಕತಮಂ, ಕೊನೆಗೆ ಯಾರು ಬಾಣದಿಂದ ಹೋಯ್ತಲ್ಲ, ಬಾಣ ತಾಗಿ ಆ ವ್ಯಾಪಾರ ಇದೆಯಲ್ಲ ಅದಕ್ಕೆ ಕರ್ಣಸಂಜ್ಞಾ ಬರುತ್ತೆ. ಬಾಣಕ್ಕೆ ಕರ್ಣಸಂಜ್ಞಾ ಬರುತ್ತೆ. ಬಾಣಸ್ಯ ಕರ್ಣತ್ವಂ. ಅಸ್ತು ಕರ್ತಕರ್ಣಯೋಃ ತೃತೀಯ. ಕರ್ತೃಶಬ್ದಕ್ಕೂ ಶಬ್ದಕ್ಕೂ ತೃತೀಯ ಸಿಗಬಹುದು. ಯಾವಾಗ ಕರ್ತೃಗೆ ತೃತೀಯ ಸಿಗುತ್ತೆ? ಕರ್ಮಣಿ ಪ್ರಯೋಗದಲ್ಲಿ. ಅನಭಿಹಿತೆ ಕರ್ತರಿ ಕರಣೆ ಚ ತೃತೀಯ ಸ್ಯಾತ್. ಅನಭಿಹಿತೆ ಕರ್ತರಿ ಚ ಕರಣೆ ಸ್ಯಾತ್. ಅತ್ರ ಉದಾಹರಣಂ ದತ್ತಮಸ್ತಿ. ಅನಭಿಹಿತೆ ಆವಾಗ ನಿಮ್ಮ ಕ್ರಿಯಾಪದದಿಂದ ಅದು ಅನಭಿಹಿತೆ ಇರುವಾಗ, ಅಂದರೆ ಅದನ್ನು ನಿರ್ದೇಶ ಮಾಡದಿರುವಾಗ, ಕ್ರಿಯಾಪದವು ಕರ್ತ ಮತ್ತು ಕರ್ಣ ಇವೆರಡನ್ನು ನಿರ್ದೇಶನ ಮಾಡದಿದ್ದಾವಾಗ ಅವಕ್ಕೆ ತೃತೀಯ ವಿಭಕ್ತಿ ಬರುತ್ತೆ. ತೃತೀಯ ವಿಭಕ್ತಿ ವಿಧಾಯಕ ಸೂತ್ರಮಸ್ತಿ ಯತ್. ಅನಭಿಹಿತೆ ಕರ್ತರಿ ಕರಣೆ ಚ ತೃತೀಯ ಸ್ಯಾತ್. ಉದಾಹರಣಂ ರಾಮೇಣ ಬಾಣೇನ ಹತೋ ವಾಲಿ. ಹನನಕ್ರಿಯಾಯಾಂ ಕ್ರಿಯಾ ಹತಃ ವಾಲಿ. ಅತ್ರ ಅಭಿಹಿತಃ ಕಃ? ಹತಃ ಇತ್ಯಸ್ಯ ಅಭಿಹಿತಃ अस्ति वाली. हतः इति शब्देन विहितः शब्दः अस्ति वाली. क्रियापदेन विहितः अस्ति वाली. वाली हतः. केन हतः? रामेण हतः, अपि च बाणेन हतः. तत्तु क्रियापदेन अनभिहितः. अविहितः अनभिहितः. अनभिहितकर्तरि कर्मणे च तृतीया स्यात्. अस्तु अग्रे पश्यामः. अत्र हतः इति पदे विहितः निष्ठाप्रत्ययः कर्मार्थे. ನಿಷ್ಠಾ ಪ್ರತ್ಯಯ ಅಂತಂದರೆ ತವತು ಎರಡು ಕೃದಂತಗಳಿದ್ದಾವಲ್ಲ, ಪ್ರತ್ಯಯ ಮತ್ತು ತವತು ಪ್ರತ್ಯಯ, ಇವೆರಡಕ್ಕೆ ನಿಷ್ಠಾ ಅಂತ ಸಂಜ್ಞೆ ಇದೆ. ವ್ಯಾಕರಣದಲ್ಲಿ ಒಂದು ಹೆಸರಿದೆ ನಿಷ್ಠಾ ಅಂತ. ಈ ಎರಡು ನಿಷ್ಠಾದಿಂದ ಯಾರು ವಿಹಿತಃ? ಕರ್ಮ ವಿಹಿತಃ, ಕರ್ಮಾರ್ಥೆ ವಿಹಿತಃ. ನಾತು ಕರ್ತೃರ್ಥೆ ನಾ ವಾ ಕರ್ಣಾರ್ಥೆ. एतेषां विहितः शब्दः भवति कर्मः. कर्मः यारु इल्लि वालीः. कः हतः? वालीः हतः. स कर्म भवति. निष्ठा प्रत्यय हतः इल्लि प्रत्ययान्त शब्दः हतः वालीः हतः. अत्र हतः इति क्रियापदः सः कर्तृर्थे न वा करणार्थे. ಅದು ಕರ್ಣವನ್ನು ಸೂಚಿಸೋದಿಲ್ಲ, ಕರ್ತೃವನ್ನು ಸೂಚಿಸೋದಿಲ್ಲ. ಅದು ಯಾರನ್ನು ಸೂಚಿಸುತ್ತೆ? ಕರ್ಮವನ್ನು ಸೂಚಿಸುತ್ತೆ. ಕರ್ಮಣಿ ಪ್ರಯೋಗ ಅಂತ ಅದಕ್ಕೆ ಹೇಳೋದು ತಾನೆ. ಪ್ರತ್ಯಯ ರಾಮೇಣ ಬಾಣೇನ ಹತಃ ವಾಲಿಃ. ಅತ್ರ ವಾಲಿಃ ಕರ್ಮಃ ಪ್ರತ್ಯಯೇನ ವಿಹಿತಃ ವಾಲಿಃ ಕರ್ಮಃ ವಿಹಿತಃ
कर्ता अपि च करणः न विहितः, अतः कर्ता करणं च अनभिहितम्। अनभिहिते तस्य तृतीया विभक्ति भवति। कर्तृकारकसंज्ञकात् करणसंज्ञकात् च तृतीया विभक्तिः। करणस्य अपि च करणस्य अपि कर्तृः अपि च करणात् तेषां तृतीया विभक्तिः सम्भवति इति अत्र दत्तमस्ति। अस्तु, अग्रिमसूत्रं सहयुक्ते अप्रदाने। सहयुक्ते अप्रदाने, सहयुक्ते अप्रदाने, अत्र तत्र वृत्तिः दत्तमस्ति। सहार्थशब्दानां सहार्थकशब्दानाम् इत्युक्ते सह, साकं, सार्धं, समम्, एते चत्वारः शब्दाः खलु। सह, साकं, सार्धं, समम्, एतेषां योगे सहार्थविवक्षायां च अप्रदानात् तृतीया विभक्तिः स्यात्। अप्रदानशब्दे अत्र तृतीया विभक्तिः भवति। उदाहरणं पश्यतु। उदाहरणं, पुत्रेण सह आगतः पिता। पुत्रेण सह आगतः पिता। आगतः अभिहितः पिता अस्ति, तस्य तृतीया विभक्ति न भवति। अत्र सह इति अस्ति खलु। सह केन सह? पुत्रेण सह। तत्र पुत्रः अप्रधानः, पिता प्रधानः अस्ति खलु। अतः सह इति सहार्थशब्दकप्रयोगे वर्तते। अतः अप्रधानात् विवक्षितात् पुत्रशब्दात् तृतीया विभक्ति। ಇಲ್ಲಿ ಅಪ್ರಧಾನ ಇರೋದು ಪುತ್ರ, ತಸ್ಯ ತೃತೀಯ ವಿಭಕ್ತಿ ಭವತಿ, ನ ತು ಪಿತುಃ। ಪಿತುಃ ತತ್ತು ವಿಹಿತಃ अस्ति, अत्र आगतः अस्ति खलु। पुत्रेण सह आगतः, अत्र अप्रधानः अस्ति खलु कर्ता, पुत्रः, तस्य तृतीया विभक्तिः भवति। अस्तु, अग्रे गच्छामः। चतुर्थी विभक्ति। कर्मणा यमभिप्रेति ससंप्रदानं। कर्मणा यमभिप्रेति ससंप्रदानं। कर्मसंज्ञकेन द्रव्येण यम अभिसंबद्धम् इच्छति सह संप्रदानसंज्ञं स्यात्। कर्मसंज्ञದಿಂದ यम अभिसंबद्धम् इच्छति सह संज्ञा स्यात्। उदाहरणं पश्यतु। विप्राय गां ददाति। कर्म का गां, क्रियापदः अस्ति ददाति, क्रिया अस्ति ददाति। राजः ददाति, राजः कर्ता। कर्म कः? गां, तस्य द्वितीया भवति, अनभिहिता अस्ति। गां ददाति, राजः ददाति, कां ददाति, गां ददाति। कया ददाति? विप्राय ददाति। अत्र विप्राय तस्य कर्मसंज्ञकद्रव्येण, अत्र दानकर्ता गोरूपककर्मः अस्ति। द्रव्येण विप्रम् अभिसंबद्धम् इच्छति, अतः विप्रः संप्रदानसंज्ञा स्यात्। विप्रस्य संप्रदानसंज्ञा भवति, न तु गां। गौ अस्ति खलु, तस्य न भवति। विप्रः यः तस्य स्वीकारं करोति, अभिसंबद्धं कर्मस्य अभिसंबद्धम् इच्छति, तस्य संप्रदानसंज्ञा भवति। चतुर्थी संप्रदाने। अन्यतो अनभिहिते संप्रदानकारके संप्रदानसंज्ञकात् शब्दात् चतुर्थी स्यात्। संप्रदानसंज्ञा यस्य अस्ति तस्य संप्रदान चतुर्थी विभक्ति स्यात्। विप्राय गां ददाति चैत्रः। कः ददाति? चैत्रः ददाति। अत्र ती शब्दः इत्याख्यातप्रत्ययेन दानकर्ता कः भवति? विप्राय गां ददाति चैत्रः। अत्र ती शब्देन इत्याख्यातप्रत्ययेन
दानकर्ता चैत्रः अभिहितः। चैत्रः अभिहितः अत्र न तु सम्प्रदानं सम्प्रदानार्थ स विप्रः स्वीकरोति खलु, तस्य संज्ञा भवति। विप्रः अनभिहितः क्रियापदेन ददाति इति अस्ति खलु, तस्य तेन विप्रः अनभिहितः, तस्य संप्रदानसंज्ञा भवति, तस्य चतुर्थी विभक्ति भवति। तस्मात् संप्रदानसंज्ञकात् विप्रशब्दात् चतुर्थी विभक्तिः अनभिहिते, अन्यतो अनभिहिते संप्रदानकारके संप्रदानकसंज्ञकात् शब्दात् चतुर्थी स्यात्। अस्तु, पंचमी विभक्तिः सूत्रमस्ति ध्रुवमपाये अपादानं ध्रुवमपाये अपादानं ध्रुवमपाये अपादानम्। अपाये इत्युक्ते विश्लेषे सेपरेशन्, अपाये सेपरेशन्, अपादान सेपरेशन्। साध्वे अधिभूतं कारकम् अपादानसंज्ञा स्यात्। साध्वे ಅವಧಿಭೂತಂ ಕಾರಕಂ, ಎರಡರ ಮಧ್ಯೆ ಸೆಪರೇಷನ್ ತರುವಂಥ ಕಾರ್ಯ ಇದೆಯಲ್ಲ ಅಪಾದಾನ, ತತ್ರ ಧ್ರುವಂ ಯಾವುದು ಸ್ಥಿರವಾಗಿರುತ್ತೆ ಎರಡು. ಈಗ ಅತ್ರ ಉದಾಹರಣಂ ದತ್ತಮಸ್ತಿ ಖಲು, ಉದಾಹರಣಂ ವೃಕ್ಷಾತ್ ಫಲಂ ಪತತಿ, ಅತ್ರ ಸ್ಥಿರವಸ್ತು अस्ति वृक्षः, फलं विश्लेष अपादानं भवति, तस्य सेपरेशन्, तस्य दूरीकरणं, वृक्षात् दूरीकरणं भवति। वृक्षात् वृक्षः ध्रुवमस्ति, ಧ್ರುವಂ ಅಪಾಯೇ ಅಪಾದಾನಂ. ಧ್ರುವ ಅಂತಂದರೆ ಸ್ಥಿರವಾಗಿರ್ತಂಥದ್ದು, ಅದು ಸ್ಥಿರವಾಗಿಯೇ ಇರಬೇಕಂತೇನಿಲ್ಲ. ವೃಕ್ಷಾತ್ ಫಲಂ ಪತತಿ ಏವಮೇವ ಅಶ್ವಾತ್ ಸೈನಿಕಃ ಪತತಿ. ಅಶ್ವ ಸ್ಥಿರ ಏನು ಇರಬೇಕಾಗಿಲ್ಲ, ಬಟ್ ಅದು ಚಲಿಸ್ತಿರ್ಬೋದು, ಆದರೆ ರಿಲೇಟಿವ್ಲಿ ಅದು ಸ್ಥಿರವಾಗಿರುವಂಥದ್ದು. ಅದರಿಂದ ವೃಕ್ಷಾತ್ ಫಲಂ ಪತತಿ, ಧ್ರುವಂ ಅಂತಂದರೆ ಸ್ಥಿರವಾಗಿರುವಂಥದ್ದು. ಧ್ರುವಂ ಅಪಾಯೇ ಅಪಾದಾನಂ, ಉದಾಹರಣಂ ವೃಕ್ಷಾತ್ ಫಲಂ ಪತತಿ. ಅತ್ರ ಪತನಕರ್ತೃಫಲಂ ವೃಕ್ಷಾತ್ ವಿಶ್ಲಿಷ್ಟಂ ಸೆಪರೇಟೆಡ್ ವಿಯುಕ್ತಂ ಭವತಿ. ತದ್ ಅವಧಿಭೂತೋ ವೃಕ್ಷಃ ತಸ್ಯ ಅಪಾದಾನಸಂಜ್ಞಾ ಯಃ ಸ್ಥಿರಃ ಅಸ್ತಿ ತಸ್ಮಾತ್ ಫಲಃ ಪತತಿ, ಅತಃ ವೃಕ್ಷಸ್ಯ ಅಪಾದಾನಸಂಜ್ಞಾ ಭವತಿ. ತತ್ ಸಂಜ್ಞಾಸೂತ್ರಮಸ್ತಿ ಧ್ರುವಮಪಾಯೇ ಅಪಾದಾನಂ. अत्र अपादाने पंचमी विधिसूत्रमस्ति। अपादाने पंचमी अनवीते अपादानकारके अपादानसंज्ञकात् शब्दात् पंचमी स्यात्। यस्य अपादानसंज्ञा भवति तस्य पंचमी विभक्ति भवति। यह विभक्ति विधायकसूत्रमस्ति। अपादाने पंचमी, उदाहरणमस्ति वृक्षात् फलं पतति। अत्र ति इत्याख्यात्य प्रत्ययेन फलं कर्तुः अभिहितं, फलं पतति अल्वा, कः पतति, फलं पतति। अत्र अभिहितम् अस्ति फलं, अत्र सः कर्तृ भवति, फलम् अस्ति खलु, सः कर्तृ भवति। अभिहितमस्ति अतः कर्तृ भवति। न तु अपादानं वृक्षः अभिहितं नास्ति अत्र, अतः अनभिहित अस्ति। अनभिहिते अपादानसंज्ञका भवति, तस्मात् विश्लेषः भवति, वृक्षात् विश्लेषः भवति, अतः अपादानसंज्ञा भवति। अनभिहितः अस्ति, अनभिहिते अपादानकारके अपादानसंज्ञकात् शब्दात् पंचमी स्यात्। अनभिहितः अस्ति, अपि च अपादानसंज्ञकः अस्ति वृक्षशब्दः, अतः वृक्षस्य पंचमी विभक्तिः भवति। अस्तु, अत्र तदेव दत्तमस्ति। अनभिहिते अपादानकारके अपादानसंज्ञकात् शब्दात् पंचमी स्यात्। अस्तु, षष्ठी विभक्ति। षष्ठी शेषे अत्र पश्यतु, कारकप्रातिपदिकार्थ व्यातिरिक्तः स्वस्वामिभावादिः सम्बन्धः शेषः, तत्र षष्ठी।
षष् कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ट्येव कर्मादीनामपि सम्बन्धमात्रविवक्षायां सम्बन्धः यः बोधयति तस्य षष्ठीविभक्तिः भवति। षष्ठी कारकं नास्ति एतत् सम्बन्धः कारकं नास्ति। अत्र षष्ठीविभक्त्यर्थः एव उच्यते। राज्ञः पुरुष उदाहरणं राज्ञः पुरुष। अत्र राजा न कर्तादिकारकं न प्रातिपदिकार्थः केवलः। अतः राजा स्वामी अस्ति, पुरुषः सेवकः अस्ति। ततः सम्बन्धः अस्ति। सम्बन्धः स्वस्वामिभावरूपः। तस्मात् राजन् शब्दात् षष्ठीविभक्ति। राजः राज्ञः पुरुषः अस्ति। कः अस्ति? पुरुषः अस्ति। पुरुषः कस्य पुरुषः? राज्ञः पुरुषः। पुरुषस्य सम्बन्धः अस्ति। राजः अस्ति खलु, तस्य सह पुरुषस्य सम्बन्धः अस्ति। अतः राजस्य षष्ठीविभक्तिः भवति। अत्र कारकः नास्ति। अस्तु, एषा विभक्ति कारकं न भवति। कारकं न भवति। षष्ठीविभक्ति कारकं न भवति, एतत् ज्ञातव्यम्। अत्र केवलं सम्बन्धं द्योतयति। क्रियापदेन सह तस्य किमपि सम्बन्धं नास्ति। अस्तु, सप्तमी विभक्तिः आधारोऽधिकरणम्। आधारः अधिकरणम्। आधारोऽधिकरणं क्रियायाः। अत्र वृत्तिं पश्यामः। कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणसंज्ञा स्यात्। अधिकरणसंज्ञं स्यात्। कर्तृकर्मद्वारा यः कार्यः भवति, कर्तृकर्मद्वारा तन्निष्ठकार्ययाः तस्य आधारः कः भवति, सः एव अधिकरणसंज्ञां प्राप्नोति। अधिकरणसंज्ञा विधायकसंज्ञासूत्रमस्ति। संज्ञासूत्रमस्ति। अधिकरणो अधिकारणम्, आधारो अधिकरणम्। अत्र उदाहरणं पश्यामः। कटे आस्ते देवदत्तः। कटे आस्ते देवदत्तः। ದೇವದತ್ತ ಸ್ಯಾಟ್ ಆನ್ ಎ ಮ್ಯಾಟ್. ಆಸ್ತೆ ಅಂದರೆ ಕುಳಿತ, ಕಟೆ ಅಂತಂದರೆ ಮ್ಯಾಟ್, ಚಾಪೆ. ಕಟೆ ಆಸ್ತೆ ದೇವದತ್ತಃ. ಅತ್ರ ಆಸನಕ್ರಿಯಾ ಕರ್ತೃ ದೇವದತ್ತದ್ವಾರಾ ಆಸನಕ್ರಿಯಾಯಾः ಆಧಾರः ಕಟಃ. ಯಾವುದರ ಮೇಲೆ ಕೂತ? ಚಾಪೆ ಮೇಲೆ ಕೂತ. ಕಟೆ ಆಸ್ತೆ ದೇವದತ್ತಃ. ಆಧಾರः ದೇವದತ್ತः अधिकरणसंज्ञां भवति। कटे आस्ते देवदत्तः। स्थाल्यां पचति। अत्र पाकक्रिया कर्म तण्डुलद्वारा पाकक्रियायाः आधारः स्थाली. ಅನ್ನವನ್ನು ಯಾವುದರಲ್ಲಿ ಮಾಡ್ತೀವಿ? ತಟ್ಟೆಯಲ್ಲಿ ಅಥವಾ ಪಾತ್ರೆಯಲ್ಲಿ ಮಾಡ್ತೀವಿ. ಆ ಸ್ಥಾಲಿ ಇದೆಯಲ್ಲ, ಆ ಥಾಲಿ, ಅದಕ್ಕೆ ಸ್ಥಾಲ್ಯಾಂ ಪಚತಿ, ಅದು ಆಧಾರ ಆಗುತ್ತೆ. पचनक्रियायाः आधारः भवति स्थाली। अतः स्थाली अस्ति खलु, तस्य अधिकरणसंज्ञा भवति। अग्रे पश्यामः। मोक्षे इच्छा अस्ति। मोक्षे इच्छा अस्ति। अत्र अस्ति क्रियायाः कर्तृभूत कर्तृभूतेच्छाद्वारा अस्ति क्रियायाः आधारः मोक्षः। मोक्षस्य अधिकरणसंज्ञा भवति। मोक्षे इच्छा अस्ति। मोक्षः तस्य अधिकरणसंज्ञा भवति। अस्तु, अत्र विभक्तिविधायकसूत्रमस्ति। अग्रिमसूत्रमस्ति सप्तम् अधिकरणे च सप्तमी विभक्तिः प्राप्नोति। अधिकरणसंज्ञा यस्य अस्ति तस्य सप्तमी विभक्ति भवति। एतदत्र अर्थः अस्ति। वृत्तिं पश्यामः। अधिकरणसंज्ञकात् दूरान्तिकार्थेभ्यश्च सप्तमी स्यात्। उदाहरणे कटे अस्ति देवदत्तः, स्थाल्यां पचति, मोक्षे इच्छामस्ति इत्यादौ कट स्थाली मोक्ष एते शब्देभ्यः अधिकरणसंज्ञा अस्ति। अतः तेषां सप्तमी विभक्तिः विधीयते इति अस्य सूत्रस्य अर्थः।
यस्य पदस्य अधिकरणसंज्ञा अस्ति तत्र तस्य पदस्य सप्तमी विभक्ति विधीयते। अस्तु, अग्रे पश्यामः। अत्र उपपदविभक्तिः इत्युक्ते किम् अत्र दत्तमस्ति, पश्यतु। अत्र कारकानि निमित्तिका विभक्तिः भवति इति कृत्वा एतासां कारकविभक्तिरिति ವ್ಯವಹಾರः। ಈ ಎಲ್ಲ ಮುಂದೆ ಹಿಂದೆ ಎಲ್ಲ ನೋಡಿದ್ದೀವಲ್ಲ, ಕರ್ತೃ ಇದ್ದರೆ ಅದಕ್ಕೆ ಪ್ರಥಮ, ಕರ್ಮ ಇದ್ದರೆ ಅದಕ್ಕೆ ದ್ವಿತೀಯ ಕೊಡ್ತೀವಿ, ಕರಣ ಇದ್ದರೆ ತೃತೀಯ ಕೊಡ್ತೀವಿ. ಈ ಕಾರಕ ಇರೋದ್ರಿಂದಲೇ, ಕಾರಕ ಸಂಜ್ಞಾ ಇರೋದ್ರಿಂದಲೇ ಅದಕ್ಕೆ ಪರ್ಟಿಕ್ಯುಲರ್ ವಿಭಕ್ತಿಗಳನ್ನು ಕೊಡ್ತೀವಿ. ಈ ರೀತಿ ಕೊಡೋದಕ್ಕೆ ನಾವು ಏನಂತೀವಿ, ಕಾರಕ ವಿಭಕ್ತಿ ರೀತಿ ವ್ಯವಹಾರ, ಅದಕ್ಕೆ ಕಾರಕ ವಿಭಕ್ತಿ ಅಂತ ಹೇಳ್ತೀವಿ. ಬಾಣೇನ ಅತಃ, ಬಾಣ ಕರ್ಣ ಅತಃ ತೃತೀಯ ವಿಭಕ್ತಿ ಭವತಿ, कारक विभक्ति भवति। क्वचित् निर्दिष्टपदानाम् इत्युक्ते उपपदानां योगे विभक्तयः विहिताः भवन्ति, तासाम् उपपदविभक्ति इति नामः। तासां ಈ ಕರ್ಣಸಂಜ್ಞೆ ಅಥವಾ ಕಾರಕ ಸಂಜ್ಞೆ ಕೊಡೋದ್ರಿಂದ ಯಾವುದಕ್ಕೆ ವಿಭಕ್ತಿ ಬರುತ್ತೆ ಅದಕ್ಕೆ ಕಾರಕ ವಿಭಕ್ತಿ ಅಂತೀವಿ. ಆದರೆ ಕೆಲವು ನಿರ್ದಿಷ್ಟ ಪದಗಳು, ಕ್ವಚಿತ್ ನಿರ್ದಿಷ್ಟ ಪದಾನಾಂ उपपदानां योगे विभक्तयः भवन्ति, तासां उपपदविभक्तिरिति नामः। उदाहरणं पश्यामः। नमः, स्वस्ति इत्यादीनां प्रयोगे चतुर्थी विभक्तिर्भवति इति सा च विभक्तिः उपपदविभक्ति। ಈಗ ಚತುರ್ಥಿ ವಿಭಕ್ತಿ ನಾವು ನೋಡಿದ್ದೀವಿ. ಸಂಪ್ರದಾನ ಇದ್ದವಾಗ ಅನಭೀತಕ್ಕೆ ಅಲ್ಲಿ ನಾವು ಚತುರ್ಥಿ ವಿಭಕ್ತಿಯನ್ನು ಕೊಡ್ತೀವಿ. ವಿಪ್ರಾಯ ಗಾಂ ದದಾತಿ, ವಿಪ್ರಾಯ ಅದಕ್ಕೆ ಚತುರ್ಥಿ ವಿಭಕ್ತಿಯನ್ನು ಕೊಡ್ತೀವಿ. ಏವಮೇವ ಕೇಚನ ಶಬ್ದಾಃ ಉಪಪದಾಃ ಸಂತಿ, ತೇಷಾಂ ಸಹ ಚತುರ್ಥಿ ವಿಭಕ್ತಿಮೇವ उपयोक्तव्यम् इति अस्ति, नियमाः सन्ति। अत्र उदाहरणार्थं दत्तमस्ति, नमः, स्वस्ति इत्यादीनां प्रयोगे चतुर्थी विभक्ति भवति इति, सा च विभक्तिः उपपदविभक्तिः भवति। उदाहरणार्थं गुरवे नमः, प्रजाभ्यः स्वस्तिः इत्यादौ, प्रजाभ्यः स्वस्ति इत्यादौ। उपपदविभक्तेः कारकविभक्तेर्बलीयसी इति ನಿಯಮೋ ಅಸ್ತಿ. ಒಂದೇ ಜಾಗದಲ್ಲಿ ಒಂದೇ ಪದಕ್ಕೆ ಉಪಪದ ವಿಭಕ್ತಿಯೂ ಹಾಕ್ಬೋದು, ಕಾರಕ ವಿಭಕ್ತಿಯೂ ಹಾಕ್ಬೋದು ಅಂತ ಇರುವಾಗ ಅಲ್ಲಿ ಕಾರಕ ವಿಭಕ್ತಿ ಬಲ ಅದರ ಬಲನೇ ಜಾಸ್ತಿ ಅಂತ ಒಂದು ನಿಯಮ ಇದೆ. ಈಗ ಉಪಪದ ವಿಭಕ್ತಿ ಸ್ಪಷ್ಟಂ ಇತಿ ಮನ್ಯೆ, ತೃತೀಯ ವಿಭಕ್ತಿ ಬಾಣೇನ ಹತ ವಾಲಿ, ಅತ್ರ एतत्तु कारकविभक्ति अस्ति। बाणेन, बाणस्य कर्णसंज्ञा भवति, अतः तृतीया विभक्ति भवति। बाणेन हतः वाली, अत्र बाणस्य कारकविभक्ति भवति। पुत्रेण सह पिता आगतः, अत्र सह इति पदं पदः अस्ति, सः, तेन सह पुत्रः इति अस्ति खलु, तस्य तृतीया विभक्ति भवति। यत्र कुत्रापि सह, साकं, सार्धम् इति तस्य उपयोगः अस्ति, तत्र अप्रधानस्य तृतीया विभक्ति भवति। एते उपपदाः सन्ति, सह, साकं, सार्धं, तेषां संगम यदा अप्रधानः कर्ता अस्ति तस्य तृतीया विभक्ति भवति, तदेव उपपदविभक्ति इति। एवमेव पञ्चमी विभक्ति पश्यामः, तत्र वृक्षात् फलं पतति, तत्र अपादानार्थ, तत्तु कारकविभक्ति भवति। अपादान संज्ञा भवति, वृक्षस्य अपादानसंज्ञा भवति, अतः वृक्षस्य पञ्चमी विभक्ति भवति। व्याघ्रात् भीतः, व्याघ्रात् भीतः, अत्रापि पञ्चमी विभक्ति भवति। केन कारणेन पञ्चमी भवति? अपादानः नास्ति अत्र,
व्याघ्रात् भीतः भी भय इति शब्देन सह पंचमी विभक्ति उपयोक्तव्यम्। एषः विभक्ति अत्र उपपदविभक्ति भवति। अत्र अपादानसंज्ञा कारकः नास्ति, कारकविभक्ति नास्ति, उपपदविभक्तिः भवति। किन्तु एकमेव शब्दे उपपदे विभक्ति अपि च कारकविभक्ति द्वयोरपि संभवम् अस्ति चेत् कारकविभक्तिः बलीयसी, कारकविभक्तिः बलवान् भवति, न तु उपपदविभक्तिः इति अत्र दत्तमस्ति। उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति नियमः अस्ति। उदाहरणं पश्यामः। गुरुं नमस्कृत्य वर्धते छात्रः। वर्धते छात्रः। वर्धते इति शब्दः तस्य विहितः कः? छात्रः। वर्धते छात्रः। अत्र गुरुम् इति अस्ति खलु, नमः अपि अस्ति, गुरुः अपि अस्ति। अत्र नमः इति यदा उपयुञ्ज्मः तत्र नमः अस्ति खलु, अतः गुरवे नमस्कृत्य इति भवेत् खलु। तदा तत्र नमस्कृत्य अत्र अग्रे पश्यतु। अत्र कृ धातोः कर्मः गुरुः, गुरुः कर्मः इति द्वितीया भवति। नमः इति अव्यययोगात् चतुर्थी प्राप्तः। किन्तु कारकविभक्ति बलीयत्वात् बलीयसत्वात् द्वितीय एव भूत्वा गुरुम् इति रूपं भवति। अद्य कृ धातु अस्ति खलु, धातु कृ धातु तस्य कर्मसंज्ञा भवति गुरु कृते। गुरुम् इति शब्दः अस्ति खलु, तस्य कर्मसंज्ञा भवति। तदा गुरुं नमस्कृत्य इति भवति। नमः अस्ति, उपपदविभक्ति भवितुम् अर्हति, किन्तु अत्र कारकविभक्ति बलीयसी, अतः गुरुं नमस्कृत्य वर्धते छात्रः इति भवति, न तु गुरवे नमस्कृत्य वर्धते छात्रः। तत् असाधु प्रयोगः। गुरुं नमस्कृत्य वर्धते छात्रः एतदेव साधु प्रयोगः इति अर्थः। अस्तु, अभ्यासकार्यं पश्येम। किं न प्रयुञ्जीत इति व्याकरणनियमः अपदं न प्रयुञ्जीत इति व्याकरणनियमः। कारकं नाम किं? क्रियान्वयी पदं कारकः। क्रियान्वयी पदं कारकः। कारकसम्बन्धिनी वदामि, अत्र दत्तमस्ति। क्रियासम्बन्धिनी क्रिया निष्पादकानि सर्वाणि कारकाणि इत्युच्यन्ते। क्रियासम्बन्धानि अपि च क्रिया निष्पादकानि सर्वाणि कारकाणि। कारकं क्रियान्वयी। कारकाणि कति? 6 कारकाणि सन्ति। विभक्तयः कति? 7 विभक्तयः सन्ति, अपि च सम्बोधना विभक्ति अपि अस्ति। अस्तु, सुप्रत्ययाः केषु अर्थेषु विधीयन्ते? कारकादिषु अर्थेषु सुप्रत्ययाः विधीयन्ते। षष्ठीविभक्तिः कदा कारकविभक्तिरिति नोच्यते? कारकादिषु अविहिताः सम्बन्धार्थे विहिता। अत्र दत्तमस्ति, पुनरेकवारं वदामि। षष्ठीविभक्तिः कदा कारकविभक्तिरिति नोच्यते? सम्बन्धादीनापि कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव। ओके।
तत्र द्वितीयपृष्ठे दत्तमस्ति सम्बन्धार्थे विहिता कारकादिषु अविहितः सम्बन्धार्थे विहितः कारकादिषु अविहितः षष्ठी षष्ठी यदि सम्बन्धार्थे विहितः कारकादिषु अविहितः अस्ति अतः कारकविभक्तिः इति न उच्यते। षष्ठीविभक्तिः सम्बन्धार्थे विहितः भवति कारकादिषु अविहितः भवति अतः षष्ठीविभक्तिः कारकविभक्तिः नोच्यते। अस्तु लिंग प्रातिपदिकार्थ इत्यर्थ विवक्षितो अर्थः कः? प्रातिपदिकार्थः इत्यत्र विवक्षितो अर्थः कः? अत्र दत्तमस्ति प्रातिपदिकार्थः विवक्षित अर्थः कः? प्रातिपदिकार्थः इत्यत्र विवक्षितो अर्थः कः? अत्र दत्तमस्ति उच्चैः इति उच्यते चेत् उच्चैः इति अर्थस्य नियमेन भानं भवति। यस्य पदस्य उच्चारणमात्रेण तस्य अर्थस्य भानं भवति तदेव प्रातिपदिकार्थः इति उच्यते। तदेव प्रातिपदिकार्थः उच्यते। तस्य प्रथमा विभक्ति भवति। उच्चारणमात्रेण तस्य अर्थः नियमेन भानं भवति, तस्य अवगमनं भवति, तस्य प्रातिपदिकार्थः इति उच्यते। तस्य प्रथमा विभक्ति भवति। अस्तु लिंगमात्राधिक्ये प्रथमया उदाहरणं किं? लिंगमात्रया प्रथमा अत्र तटं तटी तटः तटः तटय्य तटम् इति अस्ति खलु। तत्र लिंगमात्रं तटः इति उच्यते चेत् पुल्लिङ्गस्य, तटी उच्यते चेत् स्त्रीलिङ्गस्य, अपि च तटम् इति उच्यते चेत् नपुंसकलिङ्गस्य अपि अवगमनं भवति। अतः लिंगमात्राधिक्ये इत्यस्य उदाहरणं भवति। प्रातिपदिकार्थसूत्रे वचनं नाम किं? प्रातिपदिकार्थसूत्रे वचनं नाम किं? वचनम् इत्युक्ते अत्र एक द्वि बहु इत्यादि शब्देभ्यः सुबन्तोत्पत्तिः कदा न स्यात्। अतः वचनमात्रः, वचनः इत्युक्ते संख्या इति भवति। संख्या इति तस्य अवगमनं भवति, तस्य अर्थं भवति। तेषां कदाचित् सुबोत्पत्तिः न स्यात् तदा तेषां ग्रहणार्थं वचनम् इति सूत्रे उक्तमस्ति। प्रातिपदिकार्थसूत्रे वचनं नाम किम्? उच्चारिते सति नियमेन अर्थस्य भानम्। ओके, अस्तु। उपपदविभक्ति इत्यस्य को अर्थः? उपपदविभक्तिः इत्यस्य को अर्थः? क्वचित् निर्दिष्टपदानां योगे यानि विभक्तयः विहिताः, निर्दिष्टः पदानां योगे यानि विभक्तयः विहिताः ते उपपदविभक्तयः। निर्दिष्टपदानां योगे यानि विभक्तयः विहिताः उपपदविभक्तिः इति अर्थः। उदाहरणार्थं नमः इति शब्दस्य योगे चतुर्थी विभक्तिः विहिता, तदेव उपपदविभक्तिः इति उच्यते। अपादानादिविषयैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। कर्मादौ अभिहिते, अत्र अपादानविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। कर्मादौ अभिहिते प्रथमा विभक्ति भवति।
यद्व्यापारा यद्व्यापाराव्यय व्यापाराव्यवधानेन यत् व्यापार अव्यवधानेन क्रियाफलं निष्पत्तिः तत् प्रकृष्टम्। क्रियाफल निष्पत्तिः तत् प्रकृष्टम्। सहार्थशब्दे सति अप्रदानात् तृतीया विभक्तिः भवति। सहायार्थशब्दे सति अप्रदानात् तृतीया विभक्ति भवति। वृक्षात् फलं पतति इत्यत्र वृक्षात् अपादानवाचकं पदं। वृक्षात् अपादानः सेपरेशन्, अपादानं वाचकं पदम्। अस्तु, चतुर्थपदं लिखत। रामं द्वितीया, मोक्षे सप्तमी, संप्रदाने चतुर्थी, करणे तृतीया, पंचमी अपादाने, सप्तमी अधिकरणे। अस्तु, अग्रे नमः चतुर्थी, साकं तृतीया। रामाय संप्रदानं, वृक्षात् अपादानम्। अस्तु, विजातीयपदं लिखत। कर्तृकर्म षष्ठी अधिकरण। षष्ठी कारकं नास्ति, अन्ये सर्वे कारकं भवति। वृक्षं रामं चिरं गोविन्दं। वृक्षं रामं गोविन्दम् एते सर्वे द्वितीया विभक्ति। चिरम् अव्ययं, चिरं नास्ति, अव्ययमस्ति। एकवचनं, सर्वज्ञवचनं, बहुवचनं, द्विवचनम्। अस्तु, अत्र सर्वज्ञवचनं विजातीयपदमस्ति। नमः रामः शिवः ब्रह्मः। अत्र नमः अव्ययमस्ति, अन्ये सर्वे नामानि सन्ति। प्रथमविभक्तौ नामानि सन्ति, रामः शिवः ब्रह्मः। नमः अव्ययमस्ति। सूत्राणि व्याख्यात। अस्तु, प्रथमः अस्ति संबोधने च। संबोधने च, अत्र संबोधने अधिके गम्येपि प्रथमा स्यात्। संबोधनार्थं प्रथमा विभक्ति स्यात्। उदाहरणार्थं हे राम। अत्र हे राम, राम इति अस्ति खलु। राम इति शब्देन प्रातिपदिकार्थः न उपेक्षितः, किन्तु संबोधनार्थ अत्र प्रथमा विभक्तिः उपयुक्ता अस्ति। अतः अत्र संबोधनार्थे प्रथमा अस्ति। अस्तु, कर्तुरीप्सिततमं कर्म। कर्तुरीप्सिततमं कर्म इत्युक्ते किम्? इत्युक्ते कर्तुः क्रियायाः आप्तुम् इष्टतमं कारकं कर्मसंज्ञां प्राप्नोति। उदाहरणार्थम् अत्र दत्तमस्ति गुरुं भजति। शिष्यः गुरुं भजति। इष्टतमम् अत्र इष्टतमम् इच्छोद्देश्यं गुरुपदार्थरूपं कारकं तस्य कर्मसंज्ञा भवति। अत्र भजति, तत् भजति, कः भजति? शिष्यः भजति। कं भजति? गुरुं भजति। अत्र इष्टतमम् उद्देश्यं गुरुपदार्थरूपं कारकम् अस्ति, तस्य कर्मसंज्ञा भवति। स्वतन्त्रकर्ता, स्वतन्त्रः कर्ता, क्रियायाः स्वातन्त्र्येण विवक्षितः अर्थः कर्ता स्यात्। अत्र चैत्रः तण्डुलं पचति। कर्ता कः? चैत्रः। सः स्वतन्त्ररूपेण सः कार्यं करोति। विहितः अस्ति, पचति इति क्रियापदेन तिङन्तेन चैत्रः विहितः अस्ति। तस्य स्वतन्त्ररूपेण सः कार्यं करोति, तस्य कर्तृसंज्ञा भवति। विवक्षितः अस्ति, तिङन्तेन विवक्षितः अस्ति, स्वतन्त्ररूपेण कार्यं करोति, तस्य विहितः अस्ति, अतः तस्य कर्तृसंज्ञा भवति।
ध्रुवमपाये अपादानं पञ्चमी तत्र अपादान संज्ञासूत्रमस्ति। ध्रुवमपाये अपादानम् अपाये विश्लेषे साध्वे अवधिभूतं कारकम् अपादानसंज्ञं स्यात्। उदाहरणं वृक्षात् फलं पतति। अत्र फलस्य विश्लिष्टं वृक्षात् भवति। फलं वृक्षात् पतनकर्तृफलं फलस्य पतनं भवति। पतनः तस्य कर्तुः फलं वृक्षात् विश्लिष्टं भवति। अतः वृक्षस्य अपादानसंज्ञा भवति। वृक्षः ध्रुव अथवा स्थिरवस्तु अस्ति, तस्मात् फलः विश्लिष्टम् अथवा तस्य दूरीकरणं भवति। अतः वृक्षस्य अपादानसंज्ञा भवति। ध्रुवम् अपाये अपादानं। ध्रुवम् इत्युक्ते स्थिरं, ध्रुवम् अपाये अपादानं। टिप्पणी लिखत। करणं इत्युक्ते किं? करणं साधकतमं करणं क्रियासिद्ध्यार्थं प्रकृष्टकारकं तस्य करणसंज्ञा भवति। प्रकृष्टकारणं यत् व्यापारव्यवधानेन क्रियाफलानि निष्पत्तिः भवति, प्रकृष्टं कारणम् अस्ति, तदेव करणम् इति। उदाहरणमस्ति रामेण बाणेन हतो वाली। अत्र बाणस्य प्रयोगः अस्ति, तदेव व्यापारः। वालेः हननं सः फलः। फलस्य प्रकृष्टतमं कारणम् अस्ति बाणः एव अत्र तस्य करणसंज्ञा भवति। साधकतमं करणं फलस्य साधनार्थं प्रकृष्टतमं कारकम् अथवा कारकं कः? बाणः। तस्य करणसंज्ञा भवति। साधकतमं करणं। करणम् इत्युक्ते व्यापारेण क्रियायाः व्यापारेण यः फलस्य निष्पत्तिः भवति, तस्य प्रकृष्टतमं कारकं तस्य करणसंज्ञा भवति। अस्तु। अधिकरणम् इत्युक्ते किम्? अधिकरणम् इत्युक्ते कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः यः भवति, तदेव अधिकरणम्। कर्तुः अपि च कर्म तयोः द्वारा क्रियायाः आधारः यः भवति, तदेव अधिकरणम् इति संज्ञां प्राप्नोति। अस्तु। सम्प्रदानं कर्मसंज्ञकेन द्रव्येण यम् अभिसम्बन्धम् इच्छति सः सम्प्रदानम्। कर्मसंज्ञकेन द्रव्येण यम् अभिसम्बन्धम् इच्छति सः सम्प्रदानम्। सम्प्रदानसंज्ञां प्राप्नोति। अत्र विप्राय गां ददाति। अत्र दानकर्ता गोरूपेण द्रव्येण गाम् इति अस्ति खलु, सः कर्मसंज्ञां प्राप्नोति। गोरूपकर्मणा द्रव्येण विप्रम् अभिसम्बन्धम् इच्छति। अतः अभिसम्बन्धम् ಅಂದರೆ गौरविस्लिಕ್ಕೆ ಅಥವಾ विप्रम् अभिसम्बन्धम् इच्छति। राजः विप्राय गां ददाति। गोरूपेण कर्मणा द्रव्येण विप्रम् अभिसम्बन्धम् इच्छति। अतः विप्रस्य सम्प्रदानसंज्ञा भवति।
कर्मणा यम् अभिप्रेति सः कर्मणा अत्र कर्मकः गां गां कर्मणा यम् अभिप्रेति सः सम्प्रदानसंज्ञां प्राप्नोति। अस्तु सम्प्रदानम् इत्युक्ते कर्मणा यम् अभिप्रेति सः सम्प्रदानम्। वाक्यानि रचयत। विप्राय घृतं ददाति। राजः विप्राय घृतं ददाति। पतति। बालः वृक्षात् पतति। कटे। देवदत्तः कटे उपविशति। स्वस्ति। छात्रेभ्यः स्वस्ति। स्वस्ति शुभं भवतु इति। छात्रेभ्यः स्वस्ति। अस्तु रेखाङ्कित कारकाणि निर्दिशत। देवदत्तः स्थाल्याम् ओदनं पचति। पचति इति क्रियापदं। देवदत्तः कर्तुः अस्ति। ओदनं कर्म अस्ति। स्थाल्याम् अधिकरणकारकः अस्ति। स्थाल्याम् अत्र विभक्तिं न लेखनीयं। कारकं निर्दिशत। कारकः अस्ति अधिकरणकारकः। अस्तु वृक्षात् फलं पतति। अत्र पतति क्रियापदमस्ति। वृक्षात् अपादानमस्ति अतः अपादानकारणं कारकं। रामेण बाणेन हतो वालिः। हतः कः हतः वालिः। वाली कर्म अस्ति अत्र। बाणेन प्रकृष्टं करणम् अस्ति अतः बाणेन इति करणसंज्ञां प्राप्नोति। करणकारकः अस्ति। गां दोग्धिपयः अनभिहिते इति सूत्रम् अस्ति खलु। तत्र गां दोग्धिपयः अत्र गाम् इति कर्मसंज्ञां प्राप्नोति। कर्मसंज्ञां प्राप्नोति अतः द्वितीया विभक्ति भवति। गां दोग्धिपयः। दोग्धि इति क्रियापदस्य उपयोगः अस्ति। अत्र दुः धातुः अस्ति। दुः धातुः अस्ति अतः गाम् इति अस्ति खलु तस्य कर्मसंज्ञा भवति। अनभिहिते इति अकथितं च क्षम्यताम् अकथितं च इति सूत्रात् अत्र गाम् इति इत्यस्य कर्मसंज्ञा भवति। गुरुं भजति शिष्यः। गुरुं भजति शिष्यः। गुरुं अत्र शिष्य भजति। अभिहिते शिष्य भजति। कः भजति। शिष्यः भजति। अभिहितः शिष्यः। अनभिहितः गुरुः अस्ति अतः कर्तुरीप्सिततमं कर्म इति कर्तुरीप्सिततमं कर्म इत्यनेन अपि च कर्मणि द्वितीया इति द्वौ सूत्रेण गुरुः कर्तुरीप्सिततमं कर्मम् इत्यनेन तस्य कर्मसंज्ञा भवति। कर्मकारकः कारकः भवति कर्मः। विभक्तिः भवति द्वितीया। अस्तु अस्तु पुत्रेण सह आगतः पिता। पुत्रेण अत्र तृतीया विभक्ति। किमर्थं तस्य सह युक्ते अप्रदाने इति सूत्रेण सह इति शब्दः अस्ति खलु। अनेन पुत्र इति अप्रदानस्य तृतीया भवति। तृतीया विभक्तिः भवति। पुत्रेण सह अत्र करणसंज्ञा भवति। पुत्रेण सह इति अस्ति अतः करणसंज्ञा भवति। कृषिकः नगरात् ग्रामं गच्छति। नगरात् अपादानं सेपरेशन्। नगरात् इत्यस्य अपादानसंज्ञा भवति। वयं लेखन्या लिखामः। लेखन्या करणसंज्ञां प्राप्नोति। लिखामः इत्यस्य प्रकृष्टं
साधनं करणं संज्ञां प्राप्नोति। अस्तु बालकैः बालिकायै माता फलं यच्छति। यच्छति यच्छ धातुः अस्ति खलु यच्छति तत्र बालिकायै इत्यस्य सम्प्रदानसंज्ञा भवति। ददाति यच्छति एतेषां तत्र बालिकायै इत्यस्य सम्प्रदानसंज्ञा भवति। किमर्थम् इत्युक्ते कर्मणा कर्मः अस्ति अत्र फलानि तेन कर्मणा यम् अभिप्रेति सः सम्प्रदानम् अभिप्रेति यम् अभिप्रेति बालिकायै अतः अत्र सम्प्रदानसंज्ञा भवति। देहात् प्राणाः अपगच्छति प्राणाः अपगच्छति अपगच्छति अत्र सेपरेशन् अपादानसंज्ञा भवति। देहात् इत्यस्य अपादानसंज्ञा भवति। देहात् प्राणाः अपगच्छन्ति पञ्चप्राणाः प्राणाः बहुवचनं देहात् सेपरेशन् देहात् तत्र देहात् इत्यस्य अपादानसंज्ञा भवति। संयोजयत जनाः जनाः कर्तृकारकम् अत्र फलानि कर्मकारकं फलानि इत्यस्य कर्मकारकं कुठारेण कुठारेण तस्य करणकारकं क्रियायाः प्रकृष्टतमं करणं करणकारकं। भिक्षुकाय भिक्षुकाय ददाति भिक्षुकाय सम्प्रदानकारकं। नगरात् नगरात् सेपरेशन् नगरात् अपादानकारकं। रामस्य रामस्य अत्र कारकः नास्ति अतः कारकं न भवति। रामस्य कारकं न भवति। लोके लोके अधिकरणाः सप्तमी भवति। लोके अधिकरणम् अधिकरणे सप्तमी। अस्तु अत्र अभ्यासकाराणि अपि समाप्यन्ते। धन्यवादाः।